नमस्ते प्रिय छात्राः, सर्वेषां कक्ष्यायां प्रति स्वागतम्। किं यूयं चलचित्रं दृष्टवन्तः? उत्तमम्। अग्रे एकं प्रश्नं। चलचित्रं कथं निर्माणं भवति? कः तस्य आधारः? कथा वा? सत्यम्। किन्तु केवलं कथा न, अपि तु कथायाः विशिष्टं रूपं चलचित्राय आवश्यकम्। तद् रूपम् एव पटकथा। अद्य अस्माकं विषयः पटकथा अस्ति। चलचित्रस्य निर्माणे अत्यन्तापेक्षितं घटकं भवति पटकथा। अस्मिन् संवादः, दृश्यवर्णनं, पात्राणां चेष्टाः, परिसरस्य विवरणं च अन्तर्भवन्ति। उदाहरणं, यदि अस्माकं कथा एकः छात्रः प्रथमवारं विद्यालयं गच्छति इति अस्ति, तर्हि पटकथायाः कथं भवेत् इति वयं पश्यामः। प्रथमः दृश्यः प्रातःकालः। विद्यालयस्य प्राङ्गणे छात्रः आगच्छति। सः चञ्चलः अस्ति। अज्ञातवातावरणं दृष्ट्वा भीतः अपि। छात्रः मनसि, अहो, अत्र मम प्रथमं दिनमस्ति। न जाने मम मित्राणि सन्ति वा न वा। तस्मिन् समये अन्यछात्रः, नमः, त्वं नवागतेषु अन्तर्गतः? छात्रः, आम्, अहं प्रथमवारं विद्यालयम् आगतः। अन्यछात्रः, चिन्ता मास्तु, अहं ते सहायं करिष्यामि। उभौ मित्रे भवतः। एषा पटकथा कथायाः दृश्यात्मकं रूपं प्रदर्शयति। दृश्ये पात्राणां क्रियाः, संवादाः, वातावरणं च स्पष्टं दृश्यं भवति। पटकथायाः अवयवाः भवति। दृश्यवर्णनं, दृश्यस्य वातावरणं, समयः, पात्राणां स्थितिः इत्यादिकं। संवादाः, पात्राणां वक्तव्यं, यः कथा सञ्चालनं करोति। चरित्रवर्णनं, पात्राणां हावभावाः, चेष्टाः, भावनाः। उत्तमपटकथा चलचित्रस्य हृदयम् अस्ति। सुन्दरः संवादाः, रोचकं दृश्यवर्णनं चलचित्रं प्रभावशालीं करोति। पटकथालेखकः कथानियन्ताम् अस्ति। सः सम्पूर्णं चलचित्रं दिशति। बालकाः, अद्य अस्माकं चर्चा पटकथाविषये आसीत्। अस्माभिः दृष्टुं यत् चित्रस्य मूलं पटकथा एव अस्ति, अथवा चलचित्रस्य निर्माणे अत्यन्तापेक्षितं घटकं भवति पटकथा। किं यूयं कदापि पटकथालेखनं कृतवन्तः? यदि कदापि न कृतवन्तः, तर्हि गृहकार्यम् अस्ति। स्वस्य जीवनस्य कस्यचित् रोचकस्य घटनायाः पटकथारूपं लिखत। त्रयाणि दृश्यानि कल्पयित्वा तेषां संवादं च निर्दिशत। दृश्यवर्णनम् उचितरूपेण लिखत। अहं सर्वेभ्यः शुभाशंसां ददामि। यूयम् उत्तमाः रचनाकारः भवितारः। लेखनं निरन्तरं कुर्वन्तु। स्वप्नानां सृजनं कुरुत। भविष्यात् भवतः नामानि चलचित्रेषु दृश्यन्ताम्। धन्यवादः।